ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ सरल संस्कृतगीताश्रवणाय सर्वेषां स्वागतम्। वयमिदानीं गीतायाः षोडशाध्यायं पठामः। षोडशाध्याये 12 श्लोकः अस्माभिः पठितः। 12 इत्युक्ते आशापाशशतैर्बद्धाः कामक्रोधपरायणाः। इदानीं किं तत्र वर्ण्यते? आसुरी सम्पत् कीदृशी भवति इति अत्र श्रीकृष्णः वर्णयति। आसुरी सम्पत् प्रथमं दैवी सम्पत् एवं भवति इति वर्णितवान्। अनन्तरं च दैवी सम्पदः फलं किम्, आसुरी सम्पदः फलं किम् इति संक्षेपेण उक्तवान्। अनन्तरं आसुरी सम्पत् अत्यन्तं बहुला खलु, अतः आसुरी सम्पदः विवरणम् अध्याय समाप्तिपर्यन्तम् आसुरी सम्पदः विवरणमेव भवति। तत्र 12 श्लोके ते कथं वसन्ति इत्युक्ते आशापाशशतैः बद्धाः भवन्ति, कामक्रोधपरायणाः भवन्ति इति अत्र वर्णितवान् खलु। इदानीम् आशा नाम कथं भवति? आशापाशशतैः बद्धाः कामक्रोधपरायणाः इति उक्तवान् खलु। आशा कथं भवति, कामः कथं भवति इति अत्र अस्मिन् अनन्तरश्लोके अर्थात् त्रयोदशश्लोके श्रीकृष्णः विस्तरेण वदति। आशा मनुष्याणाम् आशा कथं भवति, अस्माकं चिन्तनं कथं भवति इत्येव। तदेव अग्रिमश्लोके श्रीकृष्णः वर्णयति। श्रीनिवास कृपया पठतु। इदमद्य आचार्य इदमद्य मया लब्धमिदं प्राप्स्ये मनोरथम् इदमस्ति इदमपि मे भविष्यति पुनर्धनम्। इदम् अद्य अत्यन्तं सुलभः श्लोकः अत्र इदानीं, परन्तु अस्माभिः तेषाम् अर्थस्य अनुसन्धानं करणीयम्। अस्मासु कियत्पर्यन्तम् एते गुणाः सन्ति इति। अस्मासु सर्वेषु अपि एते गुणाः भवन्ति एव, परन्तु कियत्पर्यन्तं भवन्ति? 10% भवन्ति वा, 20% 20 किं प्रतिशतं भवन्ति वा, अथवा 70% भवन्ति वा इति अस्माभिः एव आत्मपरिशीलनं करणीयम्। आत्मपरिशीलनार्थमेव एते श्लोकाः। इदम् अद्य मया लब्धम्, इमं प्राप्स्ये मनोरथम्, इदम् अस्ति, इदम् अपि मे भविष्यति पुनः धनम्। अत्यन्तं सरलश्लोकः। किम् अत्र तेषां चिन्तनं कथं कथं भवति? मया इदं लब्धमेव, इदमद्य मया लब्धम्, इदं वस्तु अथवा इदं द्रव्यं कश्चित् भोग्यवस्तु, किमपि किमपि भोग्यवस्तु। अनेकानि भोग्यवस्तूनि सन्ति खलु। तेषु किमपि भोग्यवस्तु, कार् वा भवतु, अन्यत् वा भवतु, गृहं किमयं गृहम् अपेक्षितमेव सर्वैरपि। किमपि अन्यत् गेड्जेट् वा भवतु, ऐफोन् वा भवतु, किमपि वा भवतु, तत्र इदम् अद्य मया लब्धम्, अहं प्राप्तवान् अस्मि, अहमिदानीं प्राप्तवान् अस्मि। अनन्तरं च इमं प्राप्स्ये, प्राप्स्ये इति भविष्यति। इमं मनोरथं प्राप्स्ये, मनोरथः इति पुंलिङ्गशब्दः खलु, अतः इमं प्राप्स्ये मनोरथम्। अग्रिमकाले आगामिकाले अहं प्राप्स्यामि, अवश्यं प्राप्स्यामि, अवश्यं मम वशं भविष्यति इत्येव। मनोरथम् इत्युक्ते मनः एव, प्रायः मनः एव रथे उपविश्य, मनसि एव अथवा मनसि एव रथे उपविश्य लोकसञ्चारं कुर्मः वयं। मनसि एव रथे उपविश्य, ओ अहम् अमेरिकां गमिष्यामि चेत् एवं करणीयं, तत्र अन्यत्र एवं करणीयम् इत्येवं मनोरथाः अनेके भवन्ति खलु। अस्माकं मनोरथाः एवं भवितव्यं, मया एवं करणीयं, गृहस्य निर्माणम् एवं करणीयं, मम कार्यानम् एवं भवतु इत्येवम् अस्माकं मनोरथाः। मम पुत्रः एवं भवतु अथवा मम पुत्री एवं भवतु इत्येवम् अस्माकं मनोरथाः भवन्ति। एवं शङ्कराचार्य किं लिखन्ति इत्युक्ते मनसः मनोरथम् इत्युक्ते शङ्कराचार्याणां भाष्ये मनोरथं
मनस्तुष्टिकरम् इति ते लिखन्ति। मनस्तुष्टिकरम्, मनसः तुष्टिकरं, मनसः यत् वस्तु तुष्टिं ददाति। तुष्टि इत्युक्ते तत् वस्तु प्राप्य वयं सन्तोषम् अनुभवामः। तोषः, तुष्टः, तुष्टि इति वर्तते खलु। तोषः सन्तोषः, तुष्टिः, तुष्टः इत्युक्ते मनुष्यः, तुष्टः मनुष्यः। तुष्टिः भवति, यस्य तुष्टिः भवति सः तुष्टः इति। सन्तुष्टः, मनस्सन्तुष्टिकरः, मनस्सन्तुष्टिकरं मनोरथम् अहं प्राप्स्ये। मनोरथम्, अत्र मनोराज्यस्य विजृम्भणम् इत्यपि वदन्ति खलु। अस्माकं मनः तूष्णीं न तिष्ठति। मनोराज्यस्य विजृम्भणं सर्वदा भवति। एवं करणीयम्, एवं करणीयम् इत्येवं अस्माकम् आशाः भवन्ति एव, मनोरथाः भवन्ति एव। एवमेव मनसि एव रथे उपविश्य गच्छामः इति। इमं प्राप्स्ये मनोरथम्। इदमस्ति इत्युक्ते पूर्वमेव मया सञ्चितमस्ति। इतः प्रागेव मया सञ्चितमस्ति। अपि मे भविष्यति। इदमपि मे भविष्यति। इदमपि मे भविष्यति। अग्रिमसंवत्सरे वा, अग्रिमसप्ताहे वा, अग्रिममासे वा इदमपि मम इव भविष्यति। पुनः धनम् इदं भविष्यति, पुनः इदमपि धनम् इति अन्वयः। इदमपि मे भविष्यति पुनर्धनम् इत्युक्ते इदमपि पुनः इदमपि धनं मे भविष्यति इति। इदमपि धनं मे भविष्यति इति। पूर्वश्लोके अन्यायेन अर्थसञ्चयान् इति उक्तवान् खलु। अर्थसञ्चयान्, धनस्य सञ्चयः। अत एव धनस्य प्रस्तावः अत्रापि वर्तते। इदमपि मे भविष्यति पुनर्धनम् इत्युक्ते तेन अहं धनी इति ख्यातिं प्राप्स्यामि, प्रख्यातिम् अथवा प्रतिष्ठां प्राप्स्यामि इति अत्र विषयः। अत्र कामस्य विषयः, कामः कथं भवति इति। इदानीम् अनन्तरश्लोके कामस्य पूरणार्थं यः कश्चित् अवरोधः अथवा विघ्नः भवति चेत् अस्माकं क्रोधः उत्पद्यते। अस्माकं मनसि क्रोधः उत्पद्यते। कामस्य पूरणसमये कश्चित् किमपि अवरोधं करोति, तदानीं तस्योपरि किं भवति, तस्योपरि क्रोधः जायते। अयं हन्तव्यः इत्येवं क्रोधः भवति अस्माकं मनसि। तदेव अत्र अनन्तरश्लोके वर्णयति। कामानुजः क्रोधः इति उक्तवान् खलु श्रीकृष्णः। श्रीकृष्णः न उक्तवान्, सामान्य वाक्यं वर्तते। कामानुजः क्रोधः इत्येव। काम एष क्रोध एष रजोगुणसमुद्भवः इति श्रीकृष्णः उक्तवान्। काम एव क्रोधरूपेण परिणमति, क्रोध एव कामक्रोधलोभरूपेण परिणमति इत्येवं तस्य विकाराः, कामस्य एव सर्वे अपि विकाराः इति श्रीकृष्णेन पूर्वम् उक्तमासीत्। इदानीम् अनन्तरश्लोकं पश्यामः। तत्र क्रोधस्य विजृम्भणं यदा भवति तदा मनुष्याः कथं चिन्तयन्ति इत्येवम्। पठतु श्रीनिवास। तथैव आचार्य। असौ मया हतः शत्रुर्हनिष्ये चापरानपि। मनुष्य ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी। असौ मया हतः शत्रुः, असौ शत्रुः मया हतः। हनिष्ये च अपरान् शत्रून् अपि अहं हनिष्ये, अपरान् शत्रून् अपि अहं हनिष्ये। ईश्वरः अहं, भोगी ईश्वरः अहं भोगी। प्रथम वाक्ये असौ मया हतः शत्रुः हनिष्ये च अपरान् अपि इति क्रोधस्य किं तत्र क्रोधस्य विजृम्भणम्। अनन्तरश्लोके ईश्वरोऽहम् अहं भोगी इत्यत्र तत्र किम् अहङ्कारस्य विजृम्भणम्। ईश्वरः अहं भोगी, सिद्धः अहं, बलवान् सुखी। शत्रूणां हननानन्तरं किं किं चिन्तयामः, मम शत्रुः एव नास्ति, शत्रुशेषः एव नास्ति इति। शत्रुशेषं तत्र शत्रुशेषः मास्तु इति वदन्ति खलु। शत्रुशेषः भवति चेत् सः शत्रुः कदापि उत्थाय पुनः विजृम्भते। अतः शत्रुशेषः मास्तु इति एव वदामः खलु। युद्धसमये युद्धनीतिः एवमेव भवति। एवम् अत्र अस्मिन् श्लोके किं वदति, राक्षसाः सर्वेपि एवमेव भवन्ति। अथवा राक्षसाः इत्येव न, मनुष्यस्य सामान्य अनेकानां मनुष्याणाम् इदं चिन्तनं सर्वदा भवति इत्येव मम मतिः। उदाहरणतया आधुनिक इतिहासमपि पश्यामः चेत् किं पश्यामः,
आधुनिक इतिहासे हिट्लर् आसीत् इति खलु। हिट्लर् आसीत् खलु। हिट्लर् किं चिन्तयति स्म? अस्मिन् दिने अयं देशः मम वशे अस्ति, टुमारो फ्रान्स् विल् बि मैन्, अथवा श्वः फ्रान्स् मम वशे भविष्यति इत्येवं सः चिन्तयति स्म इति वयं पठामः। परन्तु इदानीन्तनकाले अपि सूपर् पवर्स् इत्यादि देशाः किं कुर्वन्ति? अयं देशः तत्र अस्मिन् देशे अन्तः कलहः उत्पादनीयः, अयं देशः अस्माकं वशे आगच्छतु, अन्यः कश्चित् देशः अस्माकं वशे आगच्छतु, सर्वोऽपि प्रपञ्चः अस्माकमेव वशे आगच्छतु इत्येवं प्रणालीः रचयित्वा ते कार्यं कुर्वन्ति खलु। ते एवमेव कार्यं कुर्वन्ति। एवमेव सा एव प्रवृत्तिः आसुरी प्रवृत्तिः अथवा राक्षसप्रवृत्तिः। तत्रैव क्रूरता भवति चेत् राक्षसप्रवृत्तिः भवति, क्रूरता नास्ति चेत् आसुरी प्रवृत्तिरेव भवति। एवम् असौ मया हतः शत्रुः, अस्य देशस्य नाशः कथं करणीयः, कथं वयम् इमं देशं जेष्यामः इत्येव तेषां मतिः भवति। असौ मया हतः शत्रुः हनिष्ये च अपरान् मनुष्यानपि अहं हनिष्ये। शङ्कराचार्याः वदन्ति वराकाः किं करिष्यन्ति इति। वराकाः मीन्स् पोर् फेलो, वट् केन् ही डू इति। वराकाः इत्युक्ते कण्टेम्प्चुवस्, अत्यन्तं किं किं करुणारहितं, करुणारहितवाक्यमेव, अत्यन्तं तृणीकृत्य न्यक्कृत्वा इति वदन्ति, न्यक्कारः इति वदन्ति। न्यक्कारः इत्युक्ते टु टोटली इग्नोर् समबडि, टिक् आफ् समबडि, न्यक्कारः इति। अथवा तृणीकरणमिति, तृणीकरणमिति सामान्यशब्दः, तृणीकरणम्। एवं वराकाः किं करिष्यन्ति इत्युक्ते पोर् फेलोस् वाट् केन् ही डू इति। वराकाः किं करिष्यन्ति इति हनिष्ये च अपरानपि। अनन्तरं किं भवति? ईश्वरः अहम्, ईश्वरः अहम् इत्युक्ते, ईश्वरः इत्युक्ते मम वशे मम पवर् एवमस्ति इति। ईशनशीलः, ईश्वरः इत्युक्ते ईशनशीलः खलु। ईशितव्यम् अथवा ईशनम् इत्युक्ते किं? लार्ड्शिप् इति। लार्ड्शिप् इति अस्माकं पवर् वर्तते, धनस्य पवर् वा फिसिकल् पवर् वा किमपि पवर्, मम मम पवर् वर्तते अथवा शक्तिः वर्तते। यो धनी भवति, ईश्वरोऽपि भवति, यः धनी भवति, सर्वे जनाः धनस्य पुरतः नमन्ति खलु। एवमेव ईश्वरः अहं यः धनी भवति स एव ईश्वरो भवति। अथवा धनेन क्रीणाति अपि, कश्चित् मनुष्यः भवति, उत्तमः मनुष्यः भवति, तमपि धनेन क्रेतुम् इच्छति अथवा धनेन क्रीणाति अपि। एवं वयं लोके पश्यामः। अनन्तरं च सिद्धोऽहम्, सिद्धः अहम्, अहं बलवान्, अहं सुखी। सिद्धः इत्युक्ते साधनेन साधनं साध्यमिति वर्तते खलु। साधनेन साध्यम्। वयं वयं सम्यक् पठित्वा किं तत्र परीक्षायाम् उत्तीर्णाः भवामः। अध्ययनमिति साधनं। तत्र परीक्षायाम् तत्र उत्तीर्णता इति वदामः खलु, तत् साध्यं, साधनं साध्यं। यदि किमपि कर्म कुर्मः चेत् धनं प्राप्स्यामः। कर्मकरणम् इति साधनं, धनम् इति साध्यं। यदा धनं प्राप्तं भवति तदानीं किं वदामः? सिद्धः इति वदामः। इदानीम् अस्माकं लक्ष्यसिद्धिः जातः इत्यपि वदामः। लक्ष्यसिद्धिः जातः अथवा वयम् इदानीं सिद्धाः इति वदामः। सिद्धोऽहम् इत्युक्ते सक्सेस्फुल् इति। सिद्धोऽहम्, सम्पन्नाः वयम् इति शङ्कराचार्याः लिखन्ति। शङ्कराचार्याः सम्पन्नाः, केन सम्पन्नाः इत्युक्ते धनेन वा पुत्रमित्रादिभिः वा। सिद्धोऽहम् धनेन सम्पन्नः अथवा गुणैः सम्पन्नः इति न वदति, धनेन सम्पन्नः अथवा बलेन सम्पन्नः अथवा किमपि शस्त्रैः सम्पन्नः इति वा इति सिद्धोऽहम्। सर्वाणि भोगसाधनानि मम समीपे एव सन्ति इति। सर्वाणि भोगसाधनानि लब्धानि मया। प्रपञ्चे यानि यानि उत्तमानि वस्तूनि सन्ति तानि सर्वाण्यपि मम समीपे सन्ति इति। रावणः एवमेव वदति खलु। तस्मिन् समये प्रपञ्चे यानि यानि
रत्नानि अथवा उत्तमानि वस्तूनि आसन् तस्य समीपे एव आसन्। एवं सिद्धोऽहं बलवान् बलवान् शारीरिकबलं वा अङ्गबलं वा अङ्गबलम् इत्युक्ते सहायाः अनेके भवन्ति तेषां राज्ये सेना भवति अथवा सहायाः अनेके भवन्ति गुण्डा अपि गुण्डाजनाः इति वदामः तेषामपि बलं भवति खलु तेषामपि सङ्घबलं वर्तते एवं बलवान् अहमेव सुखी सुखी इत्युक्ते यस्य सुखं वर्तते सः सुखी खलु अनन्तरश्लोकः अपि अत्यन्तं सुलभश्लोकः पञ्चदशश्लोकः श्रीनिवास पठतु आढ्योऽभिजनवान् अस्मि तथैव आचार्य। आढ्योऽपि जनवानस्मि कोऽन्योऽस्ति सदृशो मया यक्ष्ये दास्यामि मोदिष्य इत्यज्ञानविमोहिताः। निध्यः अभिजनवान् अस्मि कः अन्यः अस्ति सदृशः मया यक्ष्ये दास्यामि मोदिष्ये मोदिष्य इति सन्धिवशात् मोदिष्य इति भवति मोदिष्ये इति अज्ञानविमोहिताः मोदिष्य इति अज्ञानविमोहिताः अज्ञानविमोहिताः इति एक एव शब्दः इति सेपरेट् इति अज्ञानविमोहिताः इति शब्दः एक एव अज्ञानेन विमोहिताः इति अज्ञानेन विमोहिताः आढ्यः आढ्यः इत्युक्ते युक्तः सम्पन्नः धनेन आढ्यः धनाढ्यः गुणैः आढ्यः गुणाढ्यः बलेन आढ्यः बलाढ्यः एते सर्वे शब्दाः सामान्यतया वयं शृणुमः बलाढ्यः गुणाढ्यः बलाढ्यः गुणाढ्यः धनाढ्यः इत्यादि शब्दाः आढ्यः इत्युक्ते केनचित् केनचित् वस्तुना अथवा केनचित् गुणेन वा केनचित् वस्तुना एव अथवा धनेन वा सम्पन्नः इति सम्पन्नः आढ्यः somebody who is having it इति आढ्यः केन अत्र अस्मिन् सन्दर्भे केन धनेन आढ्यः बलेन आढ्यः अहम् आढ्यः बलेन बलाढ्यः धनाढ्यः इत्येव आढ्यः युक्तः विशिष्टः इत्येवम् आढ्यः अनन्तरं च अभिजनवान् अस्मि अभिजनः इत्युक्ते शङ्कराचार्याणां व्याख्या तत्र द्रष्टव्या सप्तपुरुषं श्रोत्रियत्वादिसम्पन्नः इति ते लिखन्ति ढ्यः अभिजनवान् अस्मि अभिजनवान् सप्तपुरुषं श्रोत्रियत्वादिसम्पन्नः अभिजात्यमिति अपि वदामः आभिजात्यम् इत्युक्ते अस्माकं कुलस्य गौरवं दृष्ट्वा मम कुलम् एवमस्ति मम वंशः एवं वर्तते तत् वंशं दर्शयित्वा वयं स्वगुणान् ख्यापयामः इत्युक्ते यद्यपि गुणाः न सन्ति तथापि वंशकीर्तनेन स्वस्य ख्यातिं वर्धयामः एवं जनाः कुर्वन्ति खलु अहम् अभिजनवान् अस्मि सप्तपुरुषं श्रोत्रियत्वादि सप्तपुरुषम् इत्युक्ते मम पितामहः प्रपितामहः इति सप्तपुरुषं यावत्पर्यन्तं गच्छामः तावत्पर्यन्तं ते अत्यन्तं श्रोत्रियाः आसन् अत्यन्तं महान्तः श्रोत्रियाः आसन् ते अत्यन्तं वेदपारङ्गताः अहमेव केवलं वेदपारङ्गतः नास्मि इत्येवम् अस्माकं चिन्तनं भवति ओ मम पितामहः एवम् आसीत् एवं सम्पन्नः इत्युक्ते गुणसम्पन्नः आसीत् एवं विद्यासम्पन्नः आसीत् इत्येवम् अस्माकं चिन्तनं भवति खलु अहमेव आढ्यः अहमेव उत्तमकुले जातः इति अभिजनवान् सप्तपुरुषम् अनन्तरं किं मधुसूदनव्याख्यायां धनेन वा आढ्यः अभिजनवान् कुलीनः अपि अहमेव अस्मि अतः कोऽन्योऽस्ति सदृशो मया कुलीनः इत्युक्ते उत्तमकुले जातः इति अभिजनम् इत्युक्ते कुलम् इति अभिजनवान् इत्युक्ते उत्तमवंशे जातः अहम् इति अभिजनवान् अस्मि कः अन्यः अस्ति सदृशः मया सदृशः कः अन्यः अस्ति मया सदृशः न कोऽपि अस्ति अस्मिन् लोके मया सदृशः न कोऽपि अस्ति अथवा अस्मिन् समाजे अथवा अस्मिन् ग्रामे अथवा अस्मिन् नगरे मम सदृशः न कश्चित् अस्ति इत्येव कोऽन्योऽस्ति सदृशो मया यक्ष्ये इत्युक्ते यागम् अहमेव यागं करिष्यामि यज्ञं करिष्यामि यक्ष्ये परन्तु यज्ञः इति उत्तमं कार्यं खलु
उत्तमं कार्यं स्वीकृत्य यक्ष्ये दास्यामि इति आसुरी सम्पत् कथं भवति इत्युक्ते सः चित्तशुद्ध्यर्थं वा लोकसङ्ग्रहार्थं वा यज्ञं न करोति, परन्तु आत्मनः किं दम्भप्रदर्शनार्थमेव। अत्र किं यक्ष्ये इत्युक्ते व्याख्यायां किं लिखन्ति ते, यक्ष्ये यागेनापि अन्यान् अभिभविष्यामि इति शङ्कराचार्याः लिखन्ति। यागेनापि अन्यान् अभिभविष्यामि अर्थात् यज्ञकरणेन कामपि शक्तिं प्राप्य अहम् अन्यान् अभिभविष्यामि। अभिभविष्यामि इत्युक्ते ऐ विल् बि एबल् टु डिफीट् इति, अभिभविष्यामि इति। अभिभवः, अभिभविष्यामि, अभिभवः इत्युक्ते डिफीटिङ्ग्, डिफीट्। अभिभविष्यामि इत्युक्ते ऐ डिफीट् देम्, ऐ विल् डिफीट् देम् इति। अहम् अन्यान् अभिभविष्यामि, यज्ञं कृत्वा देवता प्रसादं प्राप्य, देवतां शक्तिमपि प्राप्य, तया शक्त्या अहं मम शत्रून् अभिभविष्यामि इत्येव यक्ष्ये। अर्थात् न तु कर्मयोग, यज्ञं करोति परन्तु न तु कर्मयोगबुद्ध्या वा सात्विकबुद्ध्या वा न करोति, परन्तु अन्यान् पीडयितुमेव करोति। अग्रिम श्लोकेषु श्रीकृष्णः वा अग्रिमाध्याये श्रीकृष्णः वक्ष्यति, सा श्रद्धा राक्षसी श्रद्धा, आसुरी श्रद्धा इति तामसी श्रद्धा इति श्रीकृष्णः वदति। यक्ष्ये दास्यामि, दास्यामि इत्युक्ते दानं करिष्यामि। दानं करिष्यामि कस्मै, कस्मै दानं करिष्यामि, कस्मैचित् उत्तमजनाय न दास्यामि। कस्मैचित् उत्तमजनाय दास्यामि चेत् किं भवति, सः तूष्णीं स्वीकृत्य नमस्कृत्य गमिष्यति। परन्तु यः कश्चित् मम गुणगानं करोति चेत्, तस्मै यदि ददामि चेत् किं भवति, सः अन्यत्र गत्वा मम गुणगानं करोति। अर्थात् अत एव शङ्कराचार्याः वदन्ति नटादिभ्यः इति वदन्ति। नटादिभ्यः, नटविटादिभ्यः इत्यपि अन्यः व्याख्याकारः लिखति। नटविटाः, नटविटादिभ्यः यदि वयं दास्यामः चेत् किं भवति, ते अस्माकं गुणानां गानं कुर्वन्ति, गुणगानं कुर्वन्ति। ओ अयं महान् दानवीरः इत्येवं ते अस्मान् वर्णयन्ति, अस्माकं कीर्तनं कुर्वन्ति इत्येव। यक्ष्ये दास्यामि। एवमेव मोदिष्ये, मोदिष्ये इत्युक्ते अहं हर्षं प्राप्स्ये। मोदिष्ये इत्युक्ते मोदः, मोदः इत्युक्ते हर्षं खलु। वस्तुनः प्राप्त्यनन्तरं, कस्यचित् वस्तुनः प्राप्त्यनन्तरं यः सन्तोषः भवति स एव मोदः इति। मोदः, प्रमोदः, आनन्दः इति शब्दाः सन्ति। तत्र कश्चित् भेदः वर्तते, इदानीं सम्यक् न स्मरामि। मोदः इत्युक्ते यत्किमपि वस्तु, यः कश्चित् वस्तु, यत्किमपि वस्तु प्राप्यते चेत् प्राप्त्यनन्तरं तत्र सन्तोषः भवति खलु। अहं मोदिष्ये, अहं एतानि वस्तूनि प्राप्य सन्तोषम् अनुभविष्यामि इत्येव, हर्षं लप्स्ये। मधुसूदनाचार्याः लिखन्ति नर्तक्यादिभिः सह इति लिखन्ति। नर्तक्यादिभिः, नर्तकी, नर्तकी इत्युक्ते डान्सिङ्ग् गर्ल् इति खलु। नर्तक्यादिभिः तैः सह अहं मोदिष्ये, तैः सह न, ताभिः सह अहं मोदिष्ये इति। मनुष्यस्वभावः एव एवं भवति खलु। यदा यदा धनं भवति, किं तत्र यौवनं, धनसम्पत्तिः, प्रभुत्वम्, अविवेकिता इति श्लोकः अत्यन्तप्रसिद्धः श्लोकः खलु। यदा अस्माकं समीपं धनं भवति, यौवनमपि भवति, यौवनं वार्धके धनं भवति चेदपि किं कुर्मः, काशीं गच्छामः अथवा अन्यत्र गच्छामः। परन्तु यौवने धनं भवति चेत् किं कुर्मः, यौवने अस्माकं मनः इतस्ततः भ्रमति एव। एवमेव अहं मोदिष्ये नर्तक्यादिभिः सह इति मधुसूदनव्याख्यायां वर्तते। एवम् अहं मोदिष्ये इति अज्ञानविमोहिताः। अज्ञानविमोहिताः इत्युक्ते अज्ञानेन विविधं मोहं प्राप्ताः, अथवा विविधरूपैः, अथवा विविधरूपैः मोहं प्राप्ताः इति अज्ञानविमोहिताः इत्यत्र तेषां भाष्यं विवेकेन, ज्ञानेन, अविवेकेन विमोहिताः, विविधं मोहं, भ्रमपरम्परां प्राप्ताः। भ्रमपरम्परा इति मधुसूदनाचार्याः लिखन्ति। भ्रमपरम्परा इत्युक्ते न केवलम् एका भ्रम, परन्तु भ्रम परम्परा वर्तते।
एकस्मिन् एकस्य अनन्तरम् अन्यत् एकस्य अनन्तरम् अन्यत् एवं भ्रमपरम्परा भवति इति। समयः वर्तते, अनन्तरश्लोकं पठतु श्रीनिवास। अद्य अत्यन्तं सुलभाः श्लोकाः सन्ति। तथैव आचार्य। अनेकचित्तविभ्रान्ताः। अनेकचित्तविभ्रान्ता मोहजालसमावृताः प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च। इदानीम् अत्र किम् अस्माकं मनसि दुष्टसङ्कल्पाः अनेके भवन्ति इति पूर्वश्लोके उक्तवान् खलु। अज्ञानविमोहिताः, अज्ञानपरम्परा, मोहपरम्परा वर्तते इति। मोहपरम्परावशात् मनसि अनेके सङ्कल्पाः आगच्छन्ति। मया एवं करणीयम्, एवं करणीयम्, एवं करणीयम्। न एकः एव सङ्कल्पः, परन्तु अनेके सङ्कल्पाः भवन्ति। तदेव वदति अनेकचित्तविभ्रान्ताः इति एक एव शब्दः। समावृताः इत्यपि एक एव शब्दः। प्रसक्ताः कामभोगेषु पतन्ति नरके अशुचौ। तेषां किं भवति, अन्ते किं भवति इत्युक्ते ते सर्वेपि नरके पतन्ति, अशुचौ नरके पतन्ति। तत्र नरके अपि तत्र ग्रेडेशन् वर्तते। किञ्चिदिव सप्तविधनरकाः तत्र अधोलोकान् पश्यामः वयं। सप्तविध एवमेव यदि यः कश्चित् किमपि किञ्चित् यत्किञ्चित् पापं करोति चेत् तत्र तूष्णीं तत्र मैल्ड् नरकं प्राप्नोति। अशु किमपि अन्यत् अत्यन्तं दुष्टं कार्यं करोति चेत् अत्यन्तं दुष्टं नरकलोकं प्राप्नोति। इत्येवं नरकानामपि दशाः वर्तन्ते, एवमेव स्वर्गाणामपि दशाः वर्तन्ते इति वयं पश्यामः खलु। एते जनाः कथं भवन्ति? अनेकचित्तविभ्रान्ताः। शङ्कराचार्यः तत्र शब्दस्य किम् अर्थमपि लिखन्ति ते। कथमित्युक्ते विग्रहवाक्यमपि ते लिखन्ति। अनेकैः चित्तैः, अनेकचित्तविभ्रान्ताः इत्युक्ते अनेकैः चित्तैः विभ्रान्ताः इति ते लिखन्ति। अनेकैः अनेकैः चित्तैः विभ्रान्ताः इति शब्दस्य विविधं भ्रान्ताः, विभ्रान्ताः इत्युक्ते विविधं भ्रान्ताः इति। अनेकैः चित्तैः, अस्माकम् एकमेव चित्तं वर्तते, अनेकैः चित्तैः इति कथं वक्तुं शक्यते इत्युक्ते चित्तशब्दस्य अर्थः अत्र सङ्कल्पः इति स्वीकरणीयः। सङ्कल्पः मोहपरम्परा इति पूर्वस्मिन् श्लोके दृष्टवन्तः खलु। अतः मनसि एकं चिन्तनं भवति, अनन्तरनिमेषे अन्यत् चिन्तनं भवति, अनन्तरनिमेषे अन्यत् चिन्तनं भवति इति अनेकाः सङ्कल्पाः मनसि उत्पद्यन्ते। मया एवं इदं प्राप्तव्यं। चित्रैः विविधैः भ्रान्ताः भवामः। दुष्टसङ्कल्पैः विविधं भ्रान्ताः भवामः वयम्। अस्मिन् विषये चित्तमिति शब्दस्य अर्थः उदाहरणतया वयं वदामः, मम चित्तमत्र नास्ति इति वदामः। मम चित्तमत्र नास्ति इत्युक्ते मम मनः अन्यत्र वर्तते इत्येव। अर्थात् मनसि अन्यः सङ्कल्पः वर्तते इति। श्रीकृष्णः अपि श्रीकृष्णः न, शङ्कराचार्याणां भाष्ये अपि वयं दृष्टवन्तः। श्रीकृष्णः अपि वदति मच्चित्तः मत्परः इति वदति। मच्चित्तः, मय्येव चित्तं यस्य सः मच्चित्तः, अहमेव परः यस्य सः मत्परः इति उक्तवान् खलु। अतः चित्तः इत्युक्ते मनसः स्थापनम् एकत्र। मच्चित्तः, मय्येव चित्तं यस्य सः मच्चित्तः इति उक्तवान्। तत्र विषयः किं, तत्रैव श्रद्धा भवति। मनसः स्थापनं, श्रद्धया मनसः स्थापनं श्रीकृष्णे एव, मच्चित्तः इति। अत्र सङ्कल्पः इति। अनेकैः सङ्कल्पैः विभ्रान्ताः वयं, विविधं भ्रान्ताः, अनेकचित्तविभ्रान्ताः। एवमेव अर्थात् अनेकेषु विषयेषु चित्तं वर्तते। इदं प्राप्तव्यम्, इदं प्राप्तव्यम्, इदं प्राप्तव्यम् इति, अथवा अयं हन्तव्यः, अयं हन्तव्यः, अयं हन्तव्यः इति वा इति। न केवलं प्राप्तिविषये, परन्तु क्रोधविषये अपि। काम, क्रोध, लोभ इत्यादि सर्वेषु विषयेषु, अनेकेषु विषयेषु चित्तं भवति। अत एव अनेकचित्ताः इति। अनेकैः चित्तैः विभ्रान्ताः इत्यपि वा। अनेकचित्तविभ्रान्ताः। एवमेव मोहजालसमावृताः। जालः इत्युक्ते मत्स्यानां किं तत्र मत्स्यकारः किं करोति, जालं निर्माति।
तत्र तन्तवः भवन्ति, तत्र तन्तूनां जालः भवति। ते मत्स्याः किं भवन्ति, वराकाः मत्स्याः तत्र जाले पतन्ति। किमपि मांसखण्डाः अपि तत्र भवन्ति, मांसखण्डाः अपि भवन्ति चेत् तत्र मत्स्याः आगत्य जाले पतन्ति। अयं मत्स्यकारः जालं पुनः स्वीकृत्य ततः मत्स्यान् सर्वान् अपि तत्र स्वीकृत्य गच्छति। एवं जालं किं करोति, तान् सर्वान् अपि आवृणोति। आवृणोति मीन्स् इट् कवर्स् इट् किम् एन्वेलप्स् देम्। मत्स्याः यदा आगच्छन्ति तान् सर्वानपि जालं किं करोति, आवृणोति। आवृणोति इत्युक्ते इट् किं तत् एन्वेलप्स् देम्। एवं मोहजालेन समावृताः, मोहजालः अपि एतान् सर्वान् अपि आवृणोति। आवृणोति इत्युक्ते इट् कवर्स् एन्वेलप्स् इति। मोहजालेन समावृताः। मोह इत्युक्ते किम्, अविवेकः एव। अविवेकः एव मोहः खलु। विवेकज्ञानशून्याः इति एव मोह एव जालः। तेन आवृताः। आवृताः इत्युक्ते वेष्टिताः इति लिखन्ति। वेष्टिताः इत्युक्ते कवर्ड्, वेष्टिताः कवर्ड् एन्वेलप्ड् इति। मोहजालेन समावृताः। मत्स्याः इव जालेन बद्धाः। मत्स्याः यथा जालेन बद्धाः भवन्ति, तेन वयमपि मोहजालेन वयं सर्वे अपि बद्धाः इति। यथा मत्स्याः बद्धाः भवन्ति, वयमपि मोहजालेन बद्धाः भवामः। मोहजाले बद्धाः भवामः अथवा मोहजालेन बद्धाः भवामः, यत्किमपि भवतु। एवम् अनन्तरं किं, प्रसक्ताः। कामभोगेषु एव प्रसक्ताः। कामानां भोगेषु, कामभोगेषु इत्युक्ते कामानां भोगेषु एव प्रसक्ताः इत्युक्ते प्रकर्षेण सक्ताः, सर्वदा सक्ताः। शक्ति इत्युक्ते सङ्गः एव शक्तिः। प्रकर्षेण अस्माकं शक्तिः वर्तते इति प्रसक्ताः वयं। वयं कामभोगेषु एव, अर्थानां विषयभोगेषु एव, विषयानन्दस्य प्राप्तये एव वयं सर्वदा प्रयत्नं कुर्मः इत्येव। इत्येवं प्रसक्ताः कामभोगेषु एतेषां जनानां किं भवति, पतन्ति नरके अशुचौ। नरके इत्युक्ते वैतरण्यादौ इति शङ्कराचार्याः लिखन्ति। वैतरण्यादौ, वैतरणी इति काचित् नदी वर्तते इति अस्माकं ग्रन्थेषु पुराणेषु वर्तते खलु। मरणानन्तरं यदि पापी भवति चेत् पापी तत्र वैतरणीं नदीं प्रविश्य वैतरणीं तीर्त्वा तत्र यमलोकं गन्तव्यम् इति वा किमपि पुराणेषु वर्तते। सम्यक् न स्मरामि, परन्तु वैतरणी नदी इति तस्याः नद्याः वर्णनमपि वयं पश्यामः। पतन्ति नरके अशुचौ। अशुचौ इत्यत्र विण्मूत्रश्लेष्मादिपूर्णे इति व्याख्याकारः लिखन्ति। विण्मूत्र, विष्ठा इत्युक्ते फीकल् मैटर्, विष्ठा विष्ठा इति। आङ्ग्लभाषायाः वेस्ट् इति प्रायः काग्नेट् शब्दः इति मन्ये। विट् इत्युक्ते विष्टा, मूत्र, श्लेष्म इत्यादि पूर्णे। तत्र किं, तत्र वैतरणी नद्यां जलं न वर्तते। तत्र दुर्गन्धभूयिष्ठः एव भवति, तत्र दुर्गन्धभूयिष्ठा एव भवति नदी। तत्र किं तत्र प्रवहति इत्युक्ते मलं, मूत्रं, श्लेष्मम् इत्यादिकमेव तत्र प्रवहति। तस्यां नद्यां प्रविश्य अनन्तरं च यत्किञ्चित् पुण्यं वर्तते चेत् पुनः पुण्यलोकान् गच्छामः, पुनः मर्त्यलोकं गन्तव्यं भवति। इत्येवं खलु अस्माकं जन्म परम्परा। इत्येवं ते कामभोगेषु प्रसक्ताः पतन्ति नरके अशुचौ इति। आसुरसम्पद्युक्तानां गतिः कीदृशी भवति इत्यत्र वर्णनमस्ति। तत्र इदानीं विरमामः। कश्चित् प्रश्नः वर्तते वा श्रीनिवास? धन्यवादाः आचार्य। सुलभः, अत्यन्तं सुलभः श्लोकः एव। या गरुडपुराणे अस्ति आचार्य। गरुडपुराणे वर्णनं वर्तते, नरकानां वर्णनं वर्तते। गरुडपुराणे तत्र अनेके, न केवलं सप्तानां नरकानां, परन्तु अनेकानां नरकानां, कुम्भीपाक किमपि अन्यत् किमपि अनेके तत्र नरकाः तत्र वर्णिताः सन्ति। एवम्। धन्यवादाः आचार्य। अस्तु, हरिः ओम्, तत्सत्।